ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णकाय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्नराजाय नमः। ॐ गणाधीपाय नमः। ॐ हेरम्भाय नमः। ॐ स्कन्दपूर्वजाय नमः। ॐ गणाध्यक्षाय नमः। ॐ विनायकाय नमः। ॐ विघ्नराजाय नमः। ॐ श्रीमहागणाधिपतये नमः। नानाविधपुष्पम् अक्षतनमस्कारं समर्पयामि। तदङ्गत्वेन इति गणपति देवताभ्यो नमस्कारार्थे इति गणपति देवताभ्यो नमः नैवेद्यार्थम्। ॐ श्रीमहागणपति देवताभ्यो नमो नमः। नैवेद्यं षड्रसोपितं नानाभक्षसमान्वित्वं दधिक्षीरो घृतोपेतं नैवेद्यं निवेदयामि। सत्यं त्वा ऋतेन परिषिञ्चामि। गणपति देवता प्रसादः शिरसा गृह्णामि। गणपति देवता सम्पूर्णानुग्रहसिद्ध्यर्थं चिरञ्जीव सुखिनो भवन्तु, मनोवाञ्छा फलसिद्धिरस्तु, सर्वकालानुकूलसिद्धिरस्तु। తదంగత్వేన శ్రీమహ సరస్వతి దేవతాభ్యో నమో నమః. తీసుకోండి, పుస్తకాల పైన పోర్షన్ చేయండి. ఓం గంగే జమునే చైవ గోదావరి సరస్వతి సింధు కావేరి నర్మదా జలే సన్నిధిం కురు. 4 seconds results.